कालाभ्राभां कटाक्षैरनिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशकमविकरैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां ततस्परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहते दिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुभुः प्रणतिनं ऋषिरोधरांसां वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः देव्या ययाततमिदं जगदात्मशक्त्या निश्चेसदेव गणशक्तिसमूहमूर्त्या तामुण्डिकामखिलदेवमहर्षिपूज्यां भक्त्या नता स्म विदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु। या स्त्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जाः तां तां नता स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चादिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूता अव्याकृता हि परमा प्रकृतिस्तमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे तमत एव जनस्य सा च या मुक्तिहेतुरविचिन्त्यमहाप्रतात् मभ्यस्तसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिकासु विमलर्क्यजुषां निधाना मद्गीतरम्यपदपाठवतां जुषाम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहेन्द्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरणौरशङ्गा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं बृहत्तमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवकुपितं भ्रिकुटीकराल मुद्यच्छ साङ्गसदृशच्छवियन्यसद्यः प्राणान्मोच महिषस्तद्वीव चित्रं तैर्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवती कुलानि विज्ञातमेतधुनैव यदस्तमेतन् नीतं बलं सुविफलं महिषासुरस्य ते सम्मदा जनपदेषु धनानि तेषां विशांसि न